मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमो नमः। ओं सहस्रेरुषा पुरुषः सहस्राक्षः सहस्रपादो तपोमिं विश्वतो वृत्तवा अच्युतष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उदामृतत्वशेषानः यदन्नेनाधिरोहति एतावानस्य महिमा अथोऽध्यायागुच्छपुरुषः पादोः विश्वभूतानि त्रिपादस्यामृतं दवि त्रिपादोर्ध्वदे पुरुषः पादोः सेह भवात् पुनः ततो विश्वं यः करामदो सहस्रनाशने अभि तस्मात् विराडजायेत विराजोऽधिपुरुषः स जातोऽच्चरिष्यतः पश्चाद्भूमदोपरः।